हरि ओम नेत्राभ्यः निर्वय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः कृष्णाय नमः मत्स्योदयाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रजन्नाय नमः वृद्धाय नमः प्रजाकर्माय नमः अदोक्षिताय नमः नारसिंहाय नमः अष्टाय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः उत्तिष्ठन्तं भद्रशाचाः एतेवं बालकाः एते श्यामविरोधेन ब्रह्मप्रमथमारवे एकं भोः ॐ भवः ॐ स्वः ॐ महः ॐ जनः ॐ दवः ॐ सत्यम् अच्छोद्रेण्यं भगो देवस्य धीमहि धियो यो नः प्रचोदयात् पूज्यते ब्रह्मभूर्भुवस्वरम् श्री भगवदाग्नेय भगवत्री चतुं सुवेशोपने द्वितीयमुहूर्ते श्री महाविष्णुराग्नेय प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे नेर दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्योर्मध्यदेशे अस्मिन् वर्तमानं व्यावहारिक चान्द्रमानेन श्रीलमावसंवत्सरे शुभपक्षे शुभऋतौ शुभवासरे शुभनक्षत्र शुभयोग शुभकर्ण एवं मनोविशेषणविशिष्टायामस्यां शुभविजयमानस्य गोत्रस्यस्य गौतमसगोत्रस्य गोपालाचरणस्य सत्यवतीनन्दस्य यामिनीनन्दस्य धामिनीनं सह ब्रह्माणां गौतमसगोत्रस्य महिलामाचरणस्य लक्ष्मी नरसिंहानां सह कुटुम्बानां गौतमसगोत्रस्य कृष्णमाचरणस्य सूर्यमणिनन्दस्य ऐश्वर्यानन्दस्य हेमन्तनन्दस्य सह कुटुम्बानां ब्रह्मसगोत्रस्य अमरदेवनन्दस्य कल्याणिनन्दस्य अक्षतलक्ष्मीनन्दस्य ऋतिकानन्दं सह कुटुम्बानां सनातनगोत्रस्य अशोकचारिणन्दस्य लक्ष्मीबाईनं सन्तोषकुमारनन्दस्य नवज्योतिनन्दस्य कार्तिकेयनन्दस्य भानुप्रियानन्दस्य स्वाधीनं सह कुटुम्बानाम् उपनेलगोत्रस्य अशोकचन्द्रनन्दस्य रूपरिनन्दस्य कौशिकं सुरजातनं सह कुटुम्बानां सुपत्नसगोत्रस्य चन्द्रमूर्तिनन्दस्य वैशरिणं सह कुटुम्बानां पालकुलगोत्रस्य वेङ्कटरमणं श्रीदेविनं सायमनस्कनं सायमनोत्रिणं सह कुटुम्बानां विरोधारगोत्रस्य नारायणनन्दस्य अन्नपूर्णस्याङ्गनं कृष्णादायनं सह कुटुम्बानां पालकुलगोत्रस्य कृष्णारेड्डन्दस्य उमानन्दस्य साईप्रीतं रेड्डं सह कुटुम्बानां रेगुनलगोत्रस्य शरत्चन्द्रारेड्डं सुप्रियानन्दस्य विवेकानन्द भगवानन्दस्य देवानन्द सह कुटुम्बानां कुर्जुनलगोत्रस्य हर्षवर्धनरेड्डन्दस्य मनीषानन्दस्य नरसिंहरेड्डन्दस्य इन्दुमतीनं सह कुटुम्बानां सांख्यानगोत्रस्य श्रीचरणनन्दस्य विजयलक्ष्मणं श्रीकान्तनन्दस्य अनुषानन्दस्य वर्णिकानन्दस्य श्रीनाथनं श्रवन्तिनं सहस्रं सह कुटुम्बानां कश्यपगोत्रस्य मुकेश जयसिंहनन्दस्य सोनीनन्दस्य विकासनन्द अभिषेकं सह कुटुम्बानां जरिग्नलगोत्रस्य महिपालरेड्डन्दस्य मञ्जुलानन्दस्य यशवन्तरेड्डं कवितानं सह कुटुम्बानां सौरसेनगोत्रस्य मनोचरिनन्दस्य सुजातानन्दस्य कृष्णानन्दस्य बालाजी वेङ्कटं सह कुटुम्बानां दामरगोत्रस्य वेङ्कटरमणानन्दस्य लक्ष्मीनं सह कुटुम्बानां अपोनसगोत्रस्य मञ्जुकृष्णं हेमजानं सह कुटुम्बानां वैद्युतिमहाराजगोत्रस्य विजयकुमारनन्दस्य कल्याणनन्दस्य कृष्णवर्णिकानन्दस्य युवान् सूर्यानं सह कुटुम्बानां विपुलचन्द्रगोत्रस्य विकासानन्दस्य पावनीनन्दस्य लक्ष्मीश्रीनन्दस्य वैभवानं सह कुटुम्बानां वेगुलपालगोत्रस्य मल्लेशनन्दस्य नागमणिनन्दस्य परमेश्वरं साहित्यानन्दस्य माधवनं सह कुटुम्बानां विपलगोत्रस्य नागवेङ्कटसन्दीपनन्दस्य मोनिकानन्दस्य ज्ञानजितेन्द्रानन्दस्य वेङ्कटरामनन्दस्य श्यामलानं सह कुटुम्बानां क्षणपरगोत्रस्य नरेशनन्दस्य नागराणीनन्दस्य मनेश्वरं सात्विकनन्दस्य मन्देकनन्दस्य मनम्मनं सह कुटुम्बानां तैटिपालगोत्रस्य बाबुरावनन्दस्य शिवकुमारनन्दस्य कृष्णकिरणनन्दस्य विनय कार्तिकनन्दस्य दीप्तिमधुरनन्दस्य कियानन्दस्य रोहितानन्दस्य सह कुटुम्बानां पद्मनीलगोत्रस्य सत्यनारायणनन्दस्य चन्द्रकलानन्दस्य नवीनकुमारनन्दस्य सुनीतानन्दस्य सहस्रानन्दस्य लक्ष्मीनन्दस्य सह कुटुम्बानां यालपलगोत्रस्य मोहनरेड्डन्दस्य वालिनन्दस्य ऋषिकेशरेड्डन्दस्य सह कुटुम्बानां चरुकुनलगोत्रस्य वेणुगोपालरेड्डन्दस्य उमादेवीनन्दस्य हर्षवर्धनरेड्डन्दस्य हरिवर्धनरेड्डन्दस्य सह कुटुम्बानां पद्मनीलगोत्रस्य
शिवप्रसादनाम्निस्य स्वातिनाम्निस्य सौर्यतेजानाम्निस्य सुब्बारावनाम्निस्य वेङ्कटरमणानं सहकुटुम्बानां भारद्वाजगोत्रस्य फणिनाम्नाम्निस्य शेषुनाम्निस्य वेङ्कटश्रीकान्तनाम्निस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगौणाम्निस्य अनितानं शशिधरगौणाम्निस्य सतीशगौणाम्निस्य सुचरितानाम्निस्य आदित्यगौणाम्निस्य मृद्गानाम्निस्य विनयकुमारगौणाम्निस्य वन्दिकानाम्निस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौणाम्निस्य राधिकानाम्निस्य सौम्यानाम्निस्य विजयसाईगौणाम्निस्य श्राव्यानाम्निस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौणाम्निस्य राधिकानाम्निस्य सौम्यानाम्निस्य विजयसाईगौणाम्निस्य श्राव्यानाम्निस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नागभूषणगौणाम्निस्य स्वरूपिणाम्निस्य साईतेजगौणाम्निस्य संगीतानाम्निस्य सहकुटुम्बानां जगदावरणगोत्रस्य वेङ्कटरमणमूर्तिनाम्निस्य अरुणानाम्निस्य फल्गुनीनाम्निस्य सहकुटुम्बानां रामानुजगोत्रस्य सन्दीपनाम्निस्य श्रावणीनाम्निस्य श्रियांशैनं सहकुटुम्बानां बासुदब्रह्मर्षिगोत्रस्य नागराजनाम्निस्य श्रीलतानाम्निस्य शिवकुमारां साकङ्केनं सहकुटुम्बानां रविकुलगोत्रस्य चन्द्रमौळिनाम्निस्य वकुलादेवीनाम्निस्य पृथ्वीनाम्निस्य स्वश्मानाम्निस्य निर्वेनाम्निस्य सहकुटुम्बानां नागेशगोत्रस्य शान्तिस्वरूपात्राणाम्निस्य प्रभवीनां शयनं सहकुटुम्बानां नितिनकुलगोत्रस्य ईश्वरान् सत्यवतनाम्निस्य लोकेशनन्दितस्य गुरुचरनाम्निस्य मिहिरनं किशोरन् श्रीलतं निखिमन्त निकितनाम्निस्य गान्धीनाम्निस्य नितिनिधिश्रीणं सहकुटुम्बानां मातृगोत्रस्य सूर्यनारायणमूर्तिनाम्निस्य करुणश्रीनाम्निस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य कनकराजनाम्निस्य टीकानाम्निस्य ऋत्विकं सायरक्षितानां सहकुटुम्बानां पुण्यगोत्रस्य शिवशङ्करेण दोषं सहिष्ठन् अभिनवं सहकुटुम्बानां जिलकरगोत्रस्य वंकुमाराम्निस्य पद्मावती गणमानं सान्वनं सहकुटुम्बानां यतीश्वरमहागोत्रस्य किरणकुमाराम्निस्य प्रियांकाराम्निस्य इक्षुदानन्द देरामनं दक्षिणमहागोत्रस्य शङ्करान्त लक्ष्मीदेवीनाम्निस्य मनोहराम्निस्य भानुतेजानाम्निस्य मिहिरानाम्निस्य गौतमनं सहकुटुम्बानां मार्कण्डेयगोत्रस्य अच्युतानां शिवनानं धीरेदानं सहकुटुम्बानां वार्धवगोत्रस्य साम्बशिवदीपकनांस्य शैलजानाम्निस्य श्राव्यानाम्निस्य श्रुतिनाथ प्रभादेवनं सहकुटुम्बानां वरिष्ठमहाशिवगोत्रस्य साई दिनेशनाम्निस्य श्रावणीनाम्निस्य श्रीहानं सहकुटुम्बानां मार्कण्डेयगोत्रस्य राममोहनाम्निस्य रेणुकानाम्निस्य साई दीक्षानाम्निस्य प्रीतिनं सहकुटुम्बानां चन्द्रकुलगोत्रस्य संतोषकुमारं रजितानंद वेंकटमानं सहकुटुम्बानां गौतमगोत्रस्य भट्टाभिरामाचार्यनाम्निस्य माधवेनं सहकुटुम्बानां भार्गवगोत्रस्य रविचन्द्रनाम्निस्य रामानीलानां सहकुटुम्बानां आत्रेयगोत्रस्य एयं मंथिनाम्निस्य लक्ष्मीदेव्यानन्त लक्ष्मीरक्षानं सहकुटुम्बानां निरुगोत्रस्य रवीन्द्रनाथकं सुभाषिणी हरिकरटं कार्तिकरटनाम्निस्य रामसुब्बाल नागलक्ष्मणं सहकुटुम्बानां आर्षवृषगोत्रस्य अनुजं सहकुटुम्बानां काशीवृषगोत्रस्य प्रवीणकुमाराम्निस्य उमानाम्निस्य ऋत्विकनाथ मानसनं सहकुटुम्बानां मुत्यम्पेटगोत्रस्य सरोजिनीभायनाम्निस्य भाग्यनाम्निस्य श्रीनिवासनं कवितानं सिद्धार्थनं सहस्रनं सहकुटुम्बानां सोमराजगोत्रस्य इंदिराबाईनाम्निस्य मोहन शिवकुमारं शत्रुघ्न रविजयनं सहकुटुम्बानां पुलिगोत्रस्य राजेन्द्रनं इरवानं नितीशं नडीशं सहकुटुम्बानां पुरसालगोत्रस्य अभिषेकनाम्निस्य रेणुकानाम्निस्य अधित्रीणाम्निस्य रियांशं सहकुटुम्बानां भारद्वाजगोत्रस्य ऋतुषानाम्निस्य उमानाम्निस्य विनायकनाम्निस्य सहकुटुम्बानां मार्कण्डेयगोत्रस्य श्रीकान्तनाम्निस्य महेश्वरनमखिलं मारुष्णं सहकुटुम्बगोत्रस्य लक्ष्मणात् प्रताप यादवनाम्निस्य प्रधानानाम्निस्य श्रेयांश यादवनं सिद्धीक्ष यादवनं सहकुटुम्बानां पशुपुरेगोत्रस्य अशोककुमारं शारदानाम्निस्य हरेशनाम्निस्य विक्टोरियानाम्निस्य दियानं स्निग्धानं सहकुटुम्बानां पाण्डवगोत्रस्य बालकृष्णनाम्निस्य मञ्जुलानाम्निस्य नीरजानाम्निस्य तेजस्विनाम्निस्य मेजस्विनां देवांशं सहकुटुम्बानां वडगरगोत्रस्य सत्यवती देवीनाम्निस्य फणिकुमारं श्रीगौरीनाम्निस्य ऋषिकानां अर्जुनाम्निस्य
पार्थशरणम्यशतं श्रीरामं सहगुणं सौगर्लभद्रस्य दयानन्द यादवनन्दस्य वरलक्ष्मीनन्दस्य वाञ्छितनन्दनन्दस्य नागराज्यादनं सहब्रह्माणं पुरमालभद्रस्य रोशनन्दस्य इन्द्रनन्दस्य अक्षितानन्दस्य निष्ठानं सहकुटुम्बानां कन्नकुलभद्रस्य साईकिरणनन्दस्य प्रतिभानषण्मुखनन्दनं सहकुटुम्बानां भूतलभद्रस्य नरसिंहानन्दस्य विजयलक्ष्मण चन्द्रशेखरं लतानं सहकुटुम्बानां भूतलभद्रस्य गीताश्रीनन्दस्य राजेन चन्द्रहासनस्य परातामिनं सहकुटुम्बानां भारद्वाजगोत्रस्य रतन बालराजनन्दस्य संजय रानीनन्दस्य ऐश्वर्यानन्दस्य हरितानन्दस्य कार्तिकराजनं सहकुटुम्बानां जमदग्निगोत्रस्य शङ्कररावनन्दस्य शोभाराणीनन्दस्य शिवकुमारनन्दस्य राधिकानन्दस्य गायत्रीनन्दस्य महेशनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य जयरामगौडनन्दस्य राणीनन्दस्य अरुणकुमारनन्दस्य निकितानन्दस्य हर्षवर्धननन्दस्य सहकुटुम्बानां चन्द्रबालगोत्रस्य हरिप्रसादरेड्डनन्दस्य ज्योतिनन्दस्य जितेन्द्रप्रसादरेड्डनन्दस्य विनयप्रसादरेड्डं सहकुटुम्बानां परशुरामगोत्रस्य जयकुमारनन्दस्य लतादेवीनन्दस्य अरुद्रानन्दस्य आर्यनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासुगौनन्दस्य काव्यानन्दस्य प्रणवीनन्दस्य हेश्वरं सहकुटुम्बानां आर्यगोत्रस्य हनुमन्तरावनन्दस्य लक्ष्मीनन्दस्य पार्थानन्दस्य स्वातिनन्दस्य रुक्मिणनन्दस्य आदित्यानन्दस्य सहकुटुम्बानां सनातनगोत्रस्य रघुचारिनन्दस्य लावण्यनन्दस्य दीपकनन्दस्य पवननन्दस्य चन्दुचारिनन्दस्य सहकुटुम्बानां सनातनगोत्रस्य लोकश्रीनन्दस्य अरुणनन्दस्य वेङ्गलानन्दस्य जयम्मानन्दस्य सहकुटुम्बानां गोत्रस्य कौशेश्वर रावनन्दस्य शेषकुमारीनन्दस्य वेङ्कटसायीनन्दस्य सीतानन्दस्य सहकुटुम्बानां गार्गीगोत्रस्य संजयराणीनन्दस्य रविनन्दस्य भास्करनन्दस्य सहकुटुम्बानां कालहेगोत्रस्य सोमय्यनन्दस्य रूपादेवीनन्दस्य शरण्यनन्दस्य लितीशनन्दस्य सहकुटुम्बानां शिवगोत्रस्य साईकिरणनन्दस्य हेमरत्नशैलजनन्दस्य पद्मनं सहकुटुम्बानां बुजुर्गपालगोत्रस्य सुधाकरेण सर्वधनन्दस्य श्रीकृष्णमर्देवन सराबेवन समजीवधनं सहकुटुम्बानां टङ्गुटुर्गोत्रस्य वरुणकुमारेण दशरथन्यस्य वन्दनमोहननन्दस्य भूलक्ष्मीदेवनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य धनचक्रमोहनन्दस्य राजेश्वरीनन्दस्य हर्षवर्धनमोहनन्दस्य सहकुटुम्बानां राजगोत्रस्य सिद्धार्थनन्दस्य वैदर्शनन्दस्य शोभारणं सहकुटुम्बानां मधुरगोत्रस्य रामगोपालरेड्डनन्दस्य श्रावणनन्दस्य गोवर्धनरेड्डनन्दस्य विजयलक्ष्मण सहकुटुम्बानां मार्कण्डेयगोत्रस्य वेणुगोपालनन्दस्य वाणीश्रीनन्दस्य विवेकानन्दस्य प्रत्युषं सहकुटुम्बानां कुमारगोत्रस्य सुधीरनन्दस्य पद्मनन्दस्य राजेश्वरी नन्दनं सहकुटुम्बानां सदबालगोत्रस्य रविशङ्करनन्दस्य रजनीनन्दस्य उमामहेश्वरं विजयलक्ष्मण सहकुटुम्बानां वसिष्ठगोत्रस्य विश्वनाथ रवीन्द्रनन्दस्य निर्मलानन्द सर्वेत्नं सहकुटुम्बानां भारद्वाजगोत्रस्य मधुनारायणस्य निखिलानन्द सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीहरिहर भास्कर पल्लंबाशनवानन्दस्य मीनाक्षीदेवन प्रियस्मिन् सहकुटुम्बं टङ्गुटुर्गोत्रस्य सन्तोषरेड्डनन्दस्य उषश्रीनन्दस्य हंसिलेरेड्डनन्दस्य प्रजयरेड्डं सहकुटुम्बानां कौण्डिन्यगोत्रस्य वासन्तिगौडनन्दस्य साहिज्योतिनन्दस्य दीपांशुनं दक्षिणं साहित्यनं सहकुटुम्बानां मुनिगौडगोत्रस्य वीरप्रवीणेन चैतन्यनन्दस्य आरुषनिर्वाणं सहकुटुम्बानां शिवगोत्रस्य सेन्थिलकुमारेण स्टेल्लानं सूर्यकुमारनन्दस्य कार्तिकेयनं सहकुटुम्बं नागेन्द्रमहादेवगोत्रस्य रजनीशकुमारनन्दस्य मनीषनन्दस्य रेणुकानन्दस्य कीर्तनन्दस्य ध्रुवनन्दस्य गौतमकुमारस्य सहकुटुम्बानां गौतमगोत्रस्य फणिकुमारनन्दस्य सौजन्यनन्दस्य वेङ्कटनागरिकेशं सहकुटुम्बानां सूर्यगौडगोत्रस्य राजेन्द्रनन्दस्य सूर्येकानन्दस्य शिवरामकृष्णप्रसादनन्दस्य बालाजीप्रसादनन्दस्य कलावतीनां सहकुटुम्बानां धनञ्जयगोत्रस्य वीरवेङ्कटसत्यनारायणवादनन्दस्य वाणीनन्दस्य सुरेन्द्रवर्मानन्दस्य लक्ष्मीसज्जनशयनं
शिल्पानंद दियानं सज्जनं सहगमन देवत्रगोत्रस्य जगन्मोहननमस्य भावनं सायमासनं राजनगोत्रस्य श्री कल्याणस्य सुधारणस्य अश्वरेड्डनस्य पावननस्य टीनारेड्डनस्य यान श्रीडन सहगमन विदर्भोत्रस्य राकेशं सहगमन कोणागोत्रस्य दुर्गाप्रसादं सुप्रश्न निश्चितं कुमारं चालुके गोरप्रेणं सहगमन सुवर्णसुभद्रस्य अग्निमित्राणान्यस्य श्रुतिनान्यस्य आगष्टान्यस्य ज्ञानेश्वरं रत्नमारणं सहकुटुम्बानां परिगोत्रस्य कुमारस्य पवित्रान्यस्य गुणार्जनान्यस्य गुणवर्धनं सहकुटुम्बानां परिगोत्रस्य सहकुटुम्बानां मोहनरेड्डन श्रीकांत श्रीलक्ष्मण राजारेड्डन सहकुटुम्बानां कमंडलगोत्रस्य रंगीगौंडस्य गंगमानं साईरामगौंडं दर्शनं सहकुटुम्बानां निश्चितगोत्रस्य वेंकटगुणेश्वरं कार्तिकनंदस्य मधुरमानंदस्य महालक्ष्मीस्य इन्द्रद्वीनंदस्य श्रीनिवासरावणंदस्य सत्यवादीनं सहकुटुम्बानां काप्रवेणुगोत्रस्य राजयानन्दस्य अंजम्मानन्दस्य कृष्णानन्दस्य गंगमनं श्रीकान्तस्य मनोजनं दोषरानं सहकुटुम्बानां अचिकामगोत्रस्य राजेश्वरमवतनस्य दीपकनन्दस्य वैशालीनन्दस्य वेंकटरावनन्दस्य लीलानन्दस्य सहकुटुम्बानां पशुपुरेटगोत्रस्य श्रीकान्तनन्दस्य ममतनं श्रीरण्णस्य मुकुन्दमनोदातानन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीनिवासराजनन्दस्य कृष्णकुमारीनन्दस्य हृषिकेशनन्दस्य श्रीलक्ष्मीनन्दस्य नवीनन्दस्य अभिज्ञानन्दस्य सहकुटुम्बानां तेजलगोत्रस्य चन्द्रशेखररेड्डनन्दस्य माधुरीनन्दस्य साईकृष्णरेड्डनन्दस्य वज्रमानन्दस्य सहकुटुम्बानां भारतीयगोत्रस्य पुल्लयनन्दस्य हेमलतनं सिद्धार्थसहस्रनन्दस्य भार्गवनन्दस्य आरोहाचनं सुरतेजनं सहकुटुम्बानां कौण्डिन्यगोत्रस्य श्रीधरगौडनन्दस्य रजितानन्दस्य हर्षवर्धनं परिणयनं सहकुटुम्बं यन्त्रगोत्रस्य प्रभाकरनन्दस्य वाणीश्रीनन्दस्य नागेश्वरेण सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरसिंहानन्दस्य त्रिमित्रनाथस्य लक्ष्मीवर्धनं लीलानन्दस्य वेदानाम् आराध्यनं सहकुटुम्बानां पुलिगोलगोत्रस्य दुर्लभवेङ्कटेश्वरनन्दस्य वेङ्कटरत्नं नमेशं सहकुटुम्बानां धनाधरगोत्रस्य श्रीनिवासनन्दस्य पूर्णमानन्दस्य राहुलनन्दस्य रमेशनं सहकुटुम्बानां गुरुचन्द्रगोत्रस्य वेङ्कटेश्वरनन्दस्य लक्ष्मीनन्दस्य वेङ्कटसाईचैतन्यानं सहकुटुम्बानां मुराखडगोत्रस्य विजयकुमारनन्दस्य नागलक्ष्मण संतोषकुमारं मनुष्यं नन्दस्य श्रीरं साईकृष्ण राजेश्वरनं सहकुटुम्बानां गुंडगोत्रस्य नागराजनन्दस्य कृष्णवेणुस्य विनीतनं अक्षितनं गगनमानं सहकुटुम्बानां गिरिराजगोत्रस्य श्रीनिवासरावणन्दस्य धनलक्ष्मीनन्दस्य आदित्यनन्दस्य पार्थसारथिनन्दस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य सुनीलनन्दस्य श्रीकरणं द्विरत्नं सञ्जनं सहकुटुम्बानां टेक्नोलजीगोत्रस्य विजयगोपालनन्दस्य लक्ष्मीकुमारं शरच्चन्द्रानन्दस्य लातनसिद्धान्तचन्द्रनं सहकुटुम्बदेशगोत्रस्य नागभूषणस्य ललितानन्दस्य वीरेन्द्रनन्दस्य समरश्रीनन्दस्य आश्रितनन्दस्य अनीशनन्दस्य आज्ञानं श्रेयांशं सहकुटुम्बानां वेदगोत्रस्य कुमारवर्णनन्दस्य प्रशान्तनं यदुरकुमारनन्दस्य वेङ्कटरमणं आनन्दमानं सहकुटुम्बानां संगमगोत्रस्य मधुसूदनरावनन्दस्य पद्मावतीनन्दस्य हरिप्रसादनन्दस्य मञ्जुलानन्दस्य गगनानन्दस्य चन्द्रप्रकाशानन्दस्य ज्योत्स्नाप्रियानन्दस्य देवीशानं सहकुटुम्बानां पैडिपालगोत्रस्य अमरेन्द्ररेड्डनन्दस्य लिङ्गारेड्डनन्दस्य वसुमतीनन्दस्य विजयभास्करेड्डं हरिप्रियं तन्वीरेड्डं मन्वीरेड्डं सहकुटुम्बानां विचित्रगोत्रस्य किरणकुमारनन्दस्य माधवीनन्दस्य चिन्मयादित्यं लिङ्गन्नं सुभद्रणं सहकुटुम्बानां राजागोत्रस्य लिङ्गनन्दस्य लावण्यसञ्जनस्य मणिहासं सहकुटुम्बं जगदीश्वरगोत्रस्य विवेकानन्द लीलावतीनं विक्रान्तनन्दस्य पद्मनं महालक्ष्मणं अच्युतं सहकुटुम्बानां
श्रीनगरस्य माधवेन सहगुणगराडवर्गस्य शेखरं शिक्षणं सहगुणं गगलमादिवर्गस्य राजेश्वरस्य पुष्पानन्दस्य अभिषेकं श्रुतिप्रयाणं सहगुणमानं आत्रे गोत्रस्य वेंकट गोपालकृष्णं सत्यवारनागसुन्दरनन्दस्य वेंकटसुरेश्वरं स्मरणं लीलाहरिप्रियां सहगुणमानं मार्कण्डे गोत्रस्य श्रीनिवासान्यस्य मालतिनंस रश्मिकानं सहगुणमानं वसुन्दर गोत्रस्य साईनाथनन्दस्य माधवेन सहगुणधनानां गोत्रस्य धर्मिकनन्दस्य शोभानन्दस्य अश्वतनंस राधिकानं सहगुणमानं मैडपालगोत्रस्य वरसाईकृष्णनन्दस्य वेंकटरमणतमानन्दमानन्दस्य सहगुणमानं लक्ष्मण मणिकंठनंस नागलक्ष्मण सहगुणमानं मार्कण्डे गोत्रस्य श्रीनिवासनंस मालतिनंस रश्मिकानन्दस्य नितीशानन्दस्य ऋतिकानन्दस्य सहगुणमानं भार्गवगोत्रस्य वंशीकृष्णनन्दस्य ललितानंद सहगुणमानं काशकगोत्रस्य वट्टाभि रामारावनन्दस्य बालसरस्वतीनन्दस्य रविकुमारनन्दस्य सहगुणमानं काशकगोत्रस्य लक्ष्मीनन्दस्य आदित्यरामनन्दस्य सहगुणमानं रेचलगोत्रस्य मरसियानन्दस्य ललितानन्दस्य वरुणकुमारन् तरुणनन्दस्य वन्दनं सहगुणमानं नक्षत्रगोत्रस्य सुब्रह्मण्यनन्दस्य पल्लवीनन्दस्य नव्यश्रीनन्दस्य साईचरणनन्दस्य सहगुणमानं मीनागुलगोत्रस्य श्रीनिवासनंद दिव्यानंद वरुणदेवनंद सहगुणमानं चण्डीगुलगोत्रस्य अशोकनन्दस्य प्रेमलतानन्दस्य राहुलनन्दस्य राकेशं सहगुणमानं श्यामरावनन्दस्य निर्मलाकुमारनं दिवाकरं चरितं सहगुणमानं मधुरगोत्रस्य रमेश कुमारं सुवर्णं कार्तिकनं रमेश कुमारनन्दस्य सुवर्णनन्दस्य कार्तिकनं सहगुणमानं तिम्मेदलगोत्रस्य कृष्णयनन्दस्य निर्मलनं शिवाननं सहगुणमानं आत्रेयगोत्रस्य आदित्यनंद निहारिकानन्दस्य सहगुणमानं श्रीगोलगोत्रस्य श्रीधरनन्दस्य प्रसन्नवशन संतोषेण जयशीलं सहगुणमानं सर्वगोत्रस्य महेन्द्र यादवनन्दस्य कुमारानन्दस्य स्नेहानंद ऐश्वर्यनंद मनोषं मणिवर्धनं सहगुणमानं सहगुणमानं कौशिकगोत्रस्य लोककुमार संगीतकुमारनन्दस्य हिमाननं दिव्यांशनं सहगुणमानं देवतगोत्रस्य जयकुमारनं शेखरनन्दस्य महतेन संदीपनं सहगुणमानं धनाद्रगोत्रस्य बालयनं जनाभावनन्दस्य आनन्दनन्दस्य सौजन्यनन्दस्य तनुश्रीलक्ष्मीनन्दस्य नवमिका श्रीलक्ष्मीनं सहगुणमानं वेदुलसगोत्रस्य रामकृष्णनन्दस्य सीतालक्ष्मीनन्दस्य श्रीलक्ष्मीनन्दस्य अन्नपूर्णानं सहगुणमानं आर्यकुमारं गोत्रस्य वेंकटस्वामीनन्दस्य पद्मावतीनन्दस्य नित्यश्रीनन्दस्य आदित्यनन्दस्य संयमनं एकपनं सहगुणमानं अनन्तरशिवगोत्रस्य रतननन्दस्य राजेश्वरं सहगुणमानं नक्षत्रगोत्रस्य नरसिंहनन्दस्य स्वप्नानन्दस्य लक्ष्मीकान्तनन्दस्य हेमन्तं लक्ष्मीनाथ साईशरदनं सहगुणमानं धनाद्रगोत्रस्य बालयनं जनाभवनन्दस्य आनन्दनन्दस्य सौजन्यनन्दस्य धनुश्रीलक्ष्मी नवमिका श्रीलक्ष्मीनं सहगुणमानं वेण्डिरेकुलगोत्रस्य वेंकटरेड्डं श्रीदेविनं च मन्वितानं सहगुणमानं वेचलगोत्रस्य राघवेश्वररावनन्दस्य रमादेवीनन्दस्य रविकृष्णनन्दस्य जयादेवीनन्दस्य धन्यनागसाईश्रीनं सहगुणमानं ब्रह्मिडिशुक्लगोत्रस्य वेणुमाधवनन्दस्य मोहिनी शांतिनन्दस्य नित्यसाईश्रीनं जैत्रसाईश्रीनं सहगुणमानं आन्ध्रगोत्रस्य श्रीनिवासनन्दस्य मंजुलानन्दस्य साईकृष्णानं सखिरानं सहगुणमानं शास्त्रगोत्रस्य निखिलं तनुषनं सहगुणमानं कैशवशिवगोत्रस्य निखिलं अनुष्ठानं सहगुणमानं बालप्रगोत्रस्य महेन्द्रेनं कीर्तनं श्रीकृष्णं सहगुणमानं चंद्रज्योतिरस्य रविनन्दस्य राधिकानन्दस्य अविनाशनन्दस्य वीरास्वामीनाथ लक्ष्मीनाथ सहगुणं सौगोत्रस्य शंकरराजनन्दस्य शैलजानन्दस्य ओंकारं शिवानन्दं सहगुणमानं कुणिकलगोत्रस्य वेंकटनारायणानं सतीशावति युवराजनन्दस्य नन्दनं सहगुणमानं मैडिपालगोत्रस्य कोटवीरनारायणानन्दस्य श्रीलक्ष्मी गायत्रीगोत्रस्य मंगलवेदनं सहगुणमानं नागेश्वरगोत्रस्य
श्रीनिवासान्यस्य स्वातिरानन्यस्य ऋषिकानन्यस्य श्रीकानन्यस्य सहकुटुम्बानां सत्यकर्मरक्षस्य पादप्रकाशान्यस्य नागरेखानान्यस्य योगांशान्यस्य पाण्डवानांस्य भाग्यमानं सहकुटुम्बानाम् अक्षिणवर्गस्य यक्षवरं सत्यमनं श्यामकुमारं साईकुमारं पादेनं सहकुटुम्बानां गाडीवर्गस्य श्रीनिवासं अरविन्दानं निमितानं नितिञ्जनं सहकुटुम्बानां गणाभ्रङ्गवर्गस्य साईनान्यस्य लक्ष्मीनान्यस्य हेमन्तप्रसन्नस्य नन्दनं साईकीर्तनं सङ्गीतनं सहकुटुम्बानां अनन्यवर्गस्य पारिजातनान्यस्य वेङ्कटेशान्यस्य मन्दिरानान्यस्य लक्ष्मीदर्शनानां सहकुटुम्बानां सुबलभद्रस्य स्वप्नान्यस्य नागेशनं नितिनं सहकुटुम्बानां आत्रेयवर्गस्य कौण्डिन्यवर्गस्य वेङ्कटकृष्णपदीन्द्रनाथ लक्ष्मी नन्दने विजय कुसुमकुमारनन्दस्य विष्णुतेजकार्तिकनन्दस्य सहकुटुम्बानां कौण्डिन्यवर्गस्य प्रदीपनन्दस्य पद्मावतनन्दस्य वासन्तिनन्दस्य बालमहेशनन्दस्य सहकुटुम्बानां श्रीभगवदाग्नेय भगवद्गीर्तनकार संध्यान्त्रि देवी उपसंदेवता पूजा सर्वाङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते श्रीमात्रे नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि समर्पयामि पादयोः आद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्धाध्वर्यं समर्पयामि शुद्धोदकस्नानं समर्पयामि श्रीमात्रिणो वस्त्रार्थं पुष्पं समर्पयामि श्रीमात्रिणो वस्त्रेपार्थं पुष्पं समर्पयामि श्रीमात्रिणः यज्ञोपेतं परमं पवित्रं प्रजापतेजस्तहतं पुरस्ताहाद्वायुष्यमग्रियं प्रथमञ्चतुर्थं यज्ञोपेतं परमस्य यज्ञोपेतं अक्षतानि समर्पयामि श्रीमात्रे नमः गन्धं गन्धद्वारान्दुरादुरितां नित्यवष्टाङ्गरीशिनीं ईश्वरी गन्धर्वभूतानां तामिहापह्मयेत दिव्यश्री चन्दनं समर्पयामि आयनेति अपरायणे दूर्वारोहन्तु पुष्पणे अदाश्चपण्डसमुद्रस्य गृहायिवेलकरणार्थं पुष्पं समर्पयामि इमादमथ श्रेष्ठादय पुष्पादिवादिता भूता ब्रह्मपवित्रेण भूता सूर्यस्य रश्मिभिः वस्त्रार्थम् अलङ्करणार्थं पुष्पं समर्पयामि श्रीमात्रे नमः नानाविधपरिमलपत्रपुष्पपूजां करिष्ये ॐ ॐ प्रकृत्यै नमः विकृत्यै नमः विद्याय नमः शुद्धाय नमः शुभोत्यै नमः सरभ्ये नमः परमात्मिकाय नमः वाचे नमः पद्मालये नमः पद्माख्ये नमः पद्मसुन्दर्ये नमः पद्मप्रिये रमाय नमः पद्ममालाधरे नमः देव्यै नमः पद्मिन्ये नमः पद्मगन्धिन्ये नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः आरोहाय नमः हेत्ये नमः वसुन्धराय नमः उदारङ्गाय नमः हरिण्ये नमः हेमदेवदान्यगते नमः विद्ये नमः सेनसौम्यं जपवे स्मगतानन्दाय वरलक्ष्मी नमः वसुप्रदानाय हिरण्यप्राकाराय नमः समुद्रतुल्याय नमः जयाय नमः मङ्गलादेव्यै नमः विष्णुवाक्यस्थानसहिताय नमः नारायणसमाहिताय नमः सर्वभद्रवारण्ये नमः नवदुर्गाय नमः महाकाल्याय नमः ब्रह्मविष्णुदेवात्मकाय नमः त्रिकालन्दम्पटाय नमः भुवनेश्वर्यै नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णुवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः वेङ्कटेशाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षिताय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः कृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः ओम जातवेदस्य सनवामसोमरादि यदोदहादि वेदः नमः परमदुर्गानविस्मानादेव सन्तुन्तरेता यज्ञेदा मग्निवर्णान्तवदादि अन्तिं वयोदनीं कर्मफलैर्दुष्टाहं दुर्गां देवीगुं शरणमहं प्रपद्ये सर्वसिद्धरसे नमः ज्ञेत्वं पारयामव्यो अस्मान् स्वस्ति प्रति दुर्गानिविस्माः पूष्टपृथिवी बहुलान पृथिवी भवा लोकायतन यायतियो विश्वानिनो दुर्गाजातवेदस्सिन्धुं महावादविदाधिपतिः अग्ने अप्निमन्मनदानुनानोऽस्माकं भूत्वविदाधनूनः उदानितगुंसामानोग्रमग्निकुम्भमेव परमार्दस्तादु सनः परुजदति दुर्गानिविस्वाक्षामग्रेव अजदुरिदात्यग्निः प्रत्नाशिकमेड्यो अग्रेदाश्च होताव्यच्चदत्ति स्माञ्चाग्ने
सर्वं विप्रिय स्वायास्मभ्यञ्जसोपगमाय दृष्ट्वा गोविर्दृष्टमय्यो निजत्यन्तवेन्द्रविष्णु यमसञ्जरेमनागस्य पृष्ठमहिष्मदानो वैष्णवीं लोक इहमालयन्ताङ्गात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् दृष्टाद्दृश्याभ्यं धीमाभ्यः नानाविधपरिमलवर्गपुष्पपूजां समर्पयामि धूपम् नानाविधपरिमलवर्गपुष्पपूजां समर्पयामि धूपम् नैवेद्यं मुम्भोर्भुवस्वः समर्पयामि ओम मंत्रोष्वम ओम राजाधिराजाय उदयदाहिने नमो वयं वै श्रवणाय ब्रह्महे तमेंगा मांगा मगामाय मश्चंगाने वै श्रवणोर्दातु रघुवीराय वै श्रवणाय महाराजाय नमः ओम तद्ब्रह्म ओम तद्वायुः ओम तदात्मा ओम तत्सत्यम् ओम तत्सर्वम् ओम तत्पुरोगमः तत्सर्वति भूतेषु गुहायां विश्वमभिषेकं यज्ञसिंहकारसंकाशं विष्णुत्वं ब्रह्मत्वं प्रजापति पदतापः बोध्यधीरसमृतं ब्रह्मणोर्भुवस्सुरम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्ति तदा शिवो वेदोक्तसुवर्णं विद्या मंत्रपुष्पं समर्पयामि प्रदक्षिणं यानि यानि च पापानि जन्मान्तकृतानि जातानि तानि प्रदक्षिणे प्रदक्षिणं पदे पदे पापोऽहं पापकर्मणं पापात्मभावसम्भवात् त्राहि मां कृपया देव शरणागतवत्सल अन्यतां शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष श्री आवैद्यवता प्रदक्षिण नमस्कार साष्टांग नमस्कार अपराध नमस्कार पूजा नमस्कार मंत्रयाङ्गियायिनं भक्तिहीनं परमेश्वरीयपूजनं मया देवि परिपूर्णं तस्मै द्यावानादि षोडशोपचारपूजां समर्पयामि।